हानितः प्राप्तः लाभः। नगरे वर्धितया तुङ्गया सह ग्रामीणस्य शेखरस्य विवाहः जातः। यदा शेखरः शिक्षणं समाप्य उद्योगार्थं प्रयत्नं करोति स्म तदा एव तस्य पिता मृतः। अतः कुटुम्बस्य दायित्वं तस्य शिरसि एव आपतितम्। विवाहवयस्का अनुजा आसीत् तस्य। तदीयम् आरोग्यमपि उत्तमं न आसीत्। अतः सः उद्योगान्वेषणविचारं त्यक्त्वा ग्रामे एव कृषिकार्यं द्रष्टुम् उद्युक्तः अभवत्। ग्रामजीवनं तुङ्गायै किञ्चिदपि न अरोचत। कदाचित् सा असन्तृप्त्या पतिम् उक्तवती, वायुः प्रकाशः वा एतद् गृहं न प्रविशति। तैलपानं मूषकाणां च पीडा सर्वदा भवति। विवाहार्थं गन्तुं राममन्दिरं विना अन्यस्थलमेव नास्ति। यदि इतोपि 6 मासान् अत्रैव वसेयं तर्हि निश्चयेन उन्मत्ता भवेयम् इति। अहं 25 वर्षेभ्यः अत्र एव सन्तोषेण अस्मि। भवती नगरे आसीत् इति कारणतः क्लेशः भवन् अस्ति। अल्पे एव काले अत्र वासः अङ्गीकृतः भविष्यति, चिन्ता मास्तु इति उक्तवान् शेखरः। किन्तु दिने दिने तुङ्गायाः असन्तृप्तिः तु वर्धते स्म। अत्रान्तरे सा सख्याः विवाहार्थं नगरं गत्वा आगतवती। तदनन्तरं तु तस्याः मनसि ग्रामविषये जुगुप्सा अधिका जाता। कथञ्चित् कुटुम्बं नगरं प्रति नेतव्यम् एव इति निश्चित्य एकदा सा मातृगृहं गतवती। तत्र अश्रूणि स्रावयन्ती पितरम् उद्दिश्य उक्तवती, तात, भवान् मम आर्यपुत्राय कथञ्चित् एकं कार्यम् अन्विष्यतु। ग्रामे वासः सर्वथा न शक्यते इति। तस्याः पिता स्वस्य स्नेहितस्य द्वारा नगरसमीपे स्थिते कस्मिंश्चित् ग्रामे जामात्रे उद्योगम् अन्विष्टवान्। एतां वार्तां पुत्रीं सूचितवान् च। तुङ्गा पतिं सर्वं निवेद्य, एतस्मात् ग्रामात् अस्मान् विमोचितवान् मम पिता इति सगर्वम् उक्तवती। तदा शेखरः किञ्चित् चिन्तयित्वा यत् जातं तत् मङ्गलाय एव। तत्र वासः कृतः चेत् अनतिदूरे स्थिते नगरे मातुः उत्तमचिकित्सा कारयितुं शक्या। तथैव अनुजायाः कृते वरान्वेषणार्थम् अपि आनुकूल्यं भवेत्। कृष्यर्थं क्षेत्रम् अन्यस्मै समर्प्य गच्छाम इति उक्तवान्। अहो अविवेकिता भवतः! क्षेत्रं कृष्यर्थं यदि अन्यस्मै दद्याम तर्हि आयः बहु न्यूनः भवेत्। अतः भवतः माता अनुजा च अत्रैव स्थित्वा कर्मकराणां द्वारा कार्यं कारयताम् इति उक्तवती तुङ्गा। अनन्यगतिकया शेखरः एतं प्रस्तावम् अङ्गीकुर्वन् कृषिकार्यभारं मात्रे अनुजायै च दत्त्वा तुङ्गया सह नगरं प्रति प्रस्थितवान्। तुङ्गायै नूतनस्थलं बहु अरोचत। शेखरस्य अपि तत् कार्यम् इष्टाय जातम्। अथ कदाचित् विनायकचतुर्थी-समये ग्रामम् आगत्य गच्छन्तम् अग्रजम् उक्तवती अनुजा, आवां नवरात्रपर्वार्थम् आगत्य दीपावलीपर्यन्तं भवतः गृहे स्थास्यावः। आवां नगरं द्रष्टुम् इच्छावः इति। परन्तु अधिकदिनपर्यन्तं श्वश्रूननान्द्रोः स्वगृहे स्थितिं न इष्टवती तुङ्गा। अतः नवरात्रपर्वणः पूर्वमेव अनारोग्येण पीडिता इव अभिनयं कृत्वा सा शेखरम् उद्दिश्य, भवतः जनान् दीपावलीसमये एव आगन्तव्यम् इति सूचयतु। ताः उपावेश्य भोजयितुं मम शक्तिरेव नास्ति इति उक्तवती। असहायकः शेखरः केनचिद्द्वारा मातरम् अनुजां च सूचितवान् यत् दीपावलीसमये एव आगन्तव्यम्, न इदानीम् इति। दीपावली आगता। तदा तुङ्गा शेखरम् उद्दिश्य, नवरात्रसमये मया
कौशेयशाटिका स्वीकृता आसीत्, अतः इदानीं सुवर्णस्य वलयान् दापयतु इति उक्तवती। तदा शेखरः हसन्, अस्तु, मम माता अनुजा च प्रथमवारम् अत्र आगच्छन्त्यौ स्तः, ताभ्याम् उत्तमशाटिकाम् आनेष्यामि इति उक्तवान्। शाटिकादिकम् अनुजायाः विवाहकाले दापयितुं शक्यते। वस्तुतः भवतः समीपे अधिकं धनं नास्ति इत्यतः अहं वलयक्रयणं चिन्तितवती। यदि धनम् अस्ति तर्हि मह्यं कण्ठहारम् एव दापयतु इति अनुरोधपूर्वकम् उक्तवती तुङ्गा। शेखरः पत्नीं बहुधा हितवचनानि बोधितवान्, परन्तु सा स्वनिर्णयं न परिवर्तितवती। अतः शेखरः सायङ्काले पत्नीं भाटकवाहनेन नगरं नीतवान्। तत्र आभरणस्य आपणे काचकपेटिकायां स्थितः कण्ठहारः तुङ्गायै बहु अरोचत। तुङ्गा एतस्य मूल्यं कियत् इति पृष्टवती। तदा आपणिकः गुञ्जापरिमितस्य सुवर्णस्य मूल्यं 1,000 रूप्यकाणि। एतस्मिन् हारे 7 गुञ्जामितं सुवर्णम् अस्ति, अतः एतस्य मूल्यं 7,000 रूप्यकाणि इति उक्तवान्। यद्यपि मूल्यम् अधिकं, तथापि एषः एव कण्ठहारः आवश्यकः इति अनुरोधपूर्वकम् उक्तवती तुङ्गा। असहायकः सन् शेखरः तं हारं स्वीकृतवान्। आपणिकः हारं दर्शयन् किञ्चित् दूरे उपविष्टं प्राप्तिपत्रलेखम् उद्दिश्य, हारः 7 गुञ्जामितसुवर्णोपेतः इत्युक्त्वा हारं पेटिकायां संस्थाप्य तुङ्गायाः हस्ते दत्तवान्। प्राप्तिपत्रलेखः हारस्य भारं सम्यक् न श्रुतवान् स्यात्। सः प्राप्तिपत्रे 3,000 रूप्यकाणि इति मूल्यम् उल्लिखितवान्। प्राप्तिपत्रलेखकेन कृतं दोषं ज्ञात्वा शेखरः तं विषयम् आपणिकं वक्तुं यदा उद्युक्तः, तदा तुङ्गा, दीपावलीसमये हस्तगतां लक्ष्मीं कोऽपि मतिमान् किं निराकरोति? 3,000 रूप्यकाणि दत्वा मौनेन आगच्छतु। अवशिष्टेन धनेन वलयान् क्रेतुं शक्यते इति उक्तवती। शेखरः 3,000 रूप्यकाणि दत्त्वा बहिः आगत्य, कथञ्चित् धनम् अवशिष्टम् अस्ति किल, मात्रे अनुजायै च शाटिकां स्वीकरवाम इति उक्तवान्। किम् एतत्? अवरोधं यदि अहं न करिष्यं तर्हि तद्धनं भवता आपणिकाय दत्तम् अभविष्यत्, अतः तद्धनं मम इति उक्तवती कुपिता तुङ्गा। शेखरः उत्तरं दातुम् अशक्तः जातः। ततः तौ ग्रामम् आगतवन्तौ, परन्तु तौ गृहं गत्वा पेटिकाम् उद्घाट्य यदा दृष्टवन्तौ, तदा हारः एकत्र भग्नः दृष्टः। अनन्तरदिने तं सम्यक् कारयितुं सुवर्णकारस्य समीपं नीतवती तुङ्गा। सुवर्णकारः हारं सम्यक् परिशील्य, एषः सुवर्णस्य न इति उक्तवान्। तुङ्गायाः मनसि उद्वेगः सञ्जातः। आभरणस्य आपणिकः आवयोः नेत्रयोः पुरतः एव वञ्चनां कृतवान् अस्ति इति चिन्तयन्ती सा शेखरेण सह तस्मिन् दिने सायङ्काले एव आपणं गतवती। वञ्चकम् आपणिकं दृष्ट्वा सा कोपेन, कीदृशी वञ्चना! भवन्तं कारागृहं प्रेषयिष्यामि इति उक्त्वा हारं तस्मै दत्तवती। आपणिकः हारं दृष्ट्वा, एषः कण्ठहारः अस्माभिः विक्रीतः एव न इति उक्तवान्। इतः परं क्रीतम् एतत्, पश्यतु भवता दत्तं प्राप्तिपत्रम् इति उक्त्वा प्राप्तिपत्रं तस्मै दत्तवती तुङ्गा। आपणिकः हारस्य भारं दृष्ट्वा, एषः 7 गुञ्जमितभारयुक्तः, अस्माभिः विक्रीतस्य हारस्य भारः गुञ्जात्रयमितः। प्राप्तिपत्रं तदनुगुणम् एव अस्ति। वस्तुतः भवन्तौ अस्मान् वञ्चयितुम् एव आगतवन्तौ इति उक्तवान्। एते वञ्चयितुमेव हारस्य भारं न्यूनं लिखन्ति इति ताभ्यां ज्ञातम्।
असहायकौ तौ गृहं प्रत्यागतवन्तौ। कष्टेन सम्पादितानि 3,000 रूप्यकाणि नष्टानि जातानि। तेषां नीचबुद्धिं स्मरामि चेत् मम शरीरे कण्टकानि उत्पद्यन्ते इति उक्तवती तुङ्गा कोपातिरेकेण। तदा शेखरः, पश्यतु, भवती स्वस्य दोषं न ज्ञातवती। आदौ भवती एव आपणिकं वञ्चयितुम् इष्टवती आसीत्। आपणिकस्य नीचबुद्धिं निन्दन्ती भवती श्वश्रूननान्द्रोः विषये कथं व्यवहृतम् इति विस्मरन्ती अस्ति। आपणिकस्य विषये भवती यथा वदति तथा अहमपि भवत्याः विषये वदामि चेत् गृहे शान्तिः भवितुम् अर्हति वा इति शान्तस्वरेण उक्तवान्। तानि वचनानि श्रुतवत्याः तुङ्गायाः ज्ञानोदयः अभवत्। सा वाहनं वस्त्रापणस्य समीपे स्थगयित्वा शेखरम् उद्दिश्य, पर्वार्थं श्वश्वाः भवतः अनुजायाः च कृते शाटिकां स्वीकरवाव, आगच्छतु तावत् इति उक्तवती। पत्न्यां जातं परिवर्तनं दृष्ट्वा शेखरः अत्यन्तं सन्तुष्टः। यद्यपि 3,000 रूप्यकाणि नष्टानि अभवन्, तथापि तस्मात् प्रसङ्गात् लाभः एव जातः इति चिन्तयन् सा उत्साहेन वस्त्रापणं प्रति गतवान्। कथा समाप्ता।